श्रीगुरुभ्यो नमः। लघुशब्देन्दुशेखरः संज्ञाप्रकरणम्। इदानीं लन् सूत्रे अकारस्य इत्संज्ञा इति सिद्धान्तकौमुद्याम् उक्तं। लन् सूत्रे अकारश्च लन् सूत्रे अकारश्च इति। परन्तु परे तु इत्यारभ्य नागेशभट्टैः किमुक्तं तथा न अङ्गीकर्तव्यम् इति नागेशभट्टानाम् आशयः। तत्र एकम् उदाहृतम् अतोल् रान्तस्य इत्यत्र इल् रान्तस्य इत्यत्र लकारस्य उच्चारणं व्यर्थं। रान्तस्य इत्युक्ते एव र इति प्रत्याहारः भवितुमर्हति। रकार रेफ लकारयोः ग्रहणं भवति, पृथक् लकार उच्चारणं व्यर्थं स्यात् इति एकं कारणम्। अतः तस्य अनुनासिकत्वं न। परे तु अस्य अनुनासिकत्वे इत्युक्ते लण् इत्यत्र यदि अकारस्य अनुनासिकत्वं तर्हि तस्य इत्संज्ञा। यदि इत्संज्ञा तदानीमेव प्रत्याहारकरणं। यदि अनुनासिकत्वमेव नास्ति तदानीम् इत्संज्ञा एव नास्ति। मूलं तत्र किम् इत्युक्ते अनुनासिकत्वमेव। अतः अनुनासिकत्वं मास्तु इति अभिप्रायेण वदति। अस्य अनुनासिकत्वे अतोल् रान्तस्य इत्यत्र तावत् लकारोच्चारणं व्यर्थं स्यात्। वैयर्थ्यं परिहाराय अत्र तावत् अकारः अनुनासिकत्वेन नाङ्गीकर्तव्यः। यदि अनुनासिकः नाङ्गीक्रियते तर्हि इत्संज्ञा नास्ति। इत्संज्ञा यदि नास्ति तर्हि प्रत्याहारः नास्ति। प्रत्याहारः एव मास्तु इति अभिप्रायः। एकं कारणम् उक्तं। किञ्च इत्संज्ञकत्वे बहुषु यन् तदपि उक्तं द्वितीयः हेतुः। यदि एवं रीत्या इदानीं किञ्च अस्य इत्संज्ञकत्वे इत्युक्तं। पूर्वं परे तु अस्य अनुनासिकत्वे इत्युक्तं किल, तदेव किञ्च अस्य इत्संज्ञकत्वे इति किमर्थं तदेव भवतु। अत्र किमपि वैशिष्ट्यं भेदः विद्यते वा इति द्रष्टव्यं। स एव नागेशः अस्य अनुनासिकत्वे सति अतोल् रान्तस्य इति रा इति प्रत्याहारेणैव कार्यसिद्धिः भवितुमर्हति। लकारोच्चारणं व्यर्थम्। एवमेव अस्य अनुनासिकत्वे सति यन् पदघटितसूत्रेषु अर्धमात्रा लाघवानुरोधात अन्वर्थे रोधे यप्रत्याहारेण व्यवहरेति इति विद्यते। तत्रापि किञ्चास्य अनुनासिकत्वे इत्यपि वक्तुं शक्नुमः। तदेव पूर्वस्मिन् वाक्ये तावत् अनुनासिकत्वं कारणम्, इत्संज्ञकत्वं तावत् कार्यं। तदनन्तरम् इत्संज्ञकत्वं कारणं, प्रत्याहारः कार्यं। प्रत्याहारः कारणं तदधिकृत्य अतोल् रान्तस्य इत्यत्र तन्मास्तु। अन्यत्र तावत् किमपि कार्यं कुत्र इति भट्टोजीदीक्षितानां रीत्या उरण्रपरः इत्यत्र रा इति कार्यम्। एवञ्च यदि मूलभूतं कारणं नास्ति इति वदामः तर्हि परम्परया यानि कारणानि यानि कार्याणि तानि नैव सिद्ध्येयुः। परन्तु किमर्थं नागेशः एवम् उक्तवान् इति किञ्चित् पश्यन्तु। किञ्च अस्य इत्संज्ञकत्वे बहुषु यन्घटितसूत्रेषु अर्धमात्रालाघवानुरोधेन यप्रत्याहारेणैव व्यवहरेत्। परन्तु तथा न व्यवहृतवान्, अतः तस्य इत्संज्ञा नास्ति। एवञ्च तादृशप्रत्याहारः नास्ति, अतः तस्य इत्संज्ञा नास्ति। इत्संज्ञा नास्ति इत्युक्ते किं कारणम् इति अनुनासिकत्वं नास्ति भवतु। तृतीयः हेतुः किञ्च अनुबन्धानाम् अच् प्रत्याहारे ग्रहणाभावे सः अर्थः तस्मिन् दिने उक्तः वा? किञ्च अनुबन्धानाम् अच् प्रत्याहारे ग्रहणाभावः कुत्र इत्युक्ते प्रत्याहारेऽनुबन्धानां कथम् अज्ग्रहणेषु न इत्येव तत्र प्रश्नः कृतः। प्रत्याहारेऽनुबन्धानां कथं हल्ग्रहणेषु न इत्यपि प्रष्टुं शक्नुमः। भाष्ये तावत् अच् ग्रहणेषु इत्येव प्रश्नः कृतः। अच् ग्रहणम् इत्युक्ते
मुखनासिको किं तु ऊकालोज्झ्रस्वदीर्घप्लुतः इति अचुग्रहणं तस्मिन् अचुग्रहणे प्रत्याहारेणुबन्धानां कथम् अग्रहणेषु न तत्र अनुबन्धानां कथं न ग्रहणम् इत्युक्तं तत्र के अनुबन्धाः अयोन् नकारः ऋलक् ककारः एवं नकारः एते एव अनुबन्धाः अकारचकारयोः मध्ये अन्ये केऽपि अनुबन्धाः न सन्ति कोऽपि अनुबन्धः नास्ति त्रयः एव तत्र आचारात् इति एकः हेतुः इत्युक्ते तथा नास्ति इति अप्रधानत्वात् एते किमर्थम् आचारः नास्ति तथा व्यवहारः नास्ति किमर्थं व्यवहारः नास्ति अहं तावत् इतः परं तथा व्यवहरामि इति कश्चन वदेत् किल अतः अप्रधानः सः आ इ उ इति एते प्रधानाः नकारः अप्रधानः ऋ इति प्रधानः इति एकः द्वितीयः हेतुः यद्यपि अप्रधानः तथापि मध्यगत्वाविशेषेण मध्यगत्वम् इतरत्र यथा विद्यते तथा येषु अपि नकारककारङकारेषु मध्यगत्वं विद्यते मध्यगत्व अविशेषात् वस्तुतः तेषां ग्रहणं स्यात् किल इति पृष्टे लोपश्च बलवत्तरः इति उक्तम् तर्हि प्रत्याहारे मध्ये विद्यमानानां लोपः अवश्यं भवति इति ज्ञायते इदानीं किमर्थं प्रश्नः आरब्धः हयवरट् लण् इति विद्यते किल अथवा यण् इति प्रत्याहारः भवतु यण् इत्यत्र भट्टोजी दीक्षितानां रीत्या लण् इत्यत्र लकारोत्तर अकारः तद्रीत्या अनुनासिकः तद्रीत्या इत्संज्ञकः तद्रीत्या प्रश्नः भवति कथमित्युक्ते यण्ग्रहणरूपे प्रत्याहारे अनुबन्धानां ग्रहणं नास्ति इति प्रश्नः भवति वा न वा भवति इति स्वीकुर्मः भवति केषां ग्रहणं यण् इत्यत्र यकारोत्तर अकारस्य वकारोत्तर अकारस्य याव रेफोत्तर अकारस्य परन्तु एते त्रयः तावत् उच्चारणार्थाः इति कृत्वा एते स्वतः निवर्तन्ते एतेषां निवृत्त्यर्थं पृथक् प्रयत्नस्य आवश्यकता नास्ति तदनन्तरं यवरट् इत्यत्र टकारस्य किमर्थं ग्रहणं न इति प्रश्नः भवति तदनन्तरं लकारोत्तर अकारस्य त्वद्रीत्या तर्हि यण् ग्रहणे अनयोः द्वयोः कयोः टकारस्य अकारस्य लकारोत्तर अकारस्य अनयोः किमर्थं ग्रहणं न इति प्रश्नः स्यात् प्रश्ने सति उत्तरं स्यात् आचारः अग्रहणे आचारः प्रमाणं किमर्थम् आचारः इत्युक्ते अप्रधानत्वात् लोपश्च बलवत्तरः इति स्यात् किल तर्हि सः अज्विषये यथा प्रश्नः भवति तथा हल् विषयेपि अयं प्रश्नः भवति हल् विषयेपि अयं प्रश्नः भवति परन्तु भाष्यकारः हल् विषये एनं प्रश्नं न पृष्टवान् नापि उत्तरं दत्तवान् अज्विषये प्रश्नं कृतवान् उत्तरमपि दत्तवान् तेन किं ज्ञायते क्लेशः कुत्र इत्युक्ते अज्विषये एव क्लेशः हल् विषये क्लेशः नास्ति इति तस्य अभिप्रायः किञ्च इत्यस्य नकारोच्चारणम् अकारेण सह रप्रत्याहारे एव भवति इति न यणादिः इति ज्ञापनार्थम्
तदुक्तं वा तस्मिन् दिने? अधः विद्यमानम्। किञ्च इत्यस्य एवं पादटिप्पणीकारः विवरणं करोति। लण् इत्यत्र यदि लकारोत्तर अकारः अनुनासिकः तर्हि सः इत्संज्ञकः स्यात्। यदि इत्संज्ञः तर्हि तेन साकं प्रत्याहारः कर्तुं शक्यते। यदि प्रत्याहारः तेन त्वया तावत् रा इत्येव प्रत्याहारः क्रियते, रेफेन साकमेव प्रत्याहारः, परन्तु अन्येन येन केनापि साकं प्रत्याहारः कर्तुं शक्यते। तर्हि या इत्यपि प्रत्याहारः कर्तुं शक्यते। एवञ्च इको यणचि इत्यत्र इको य अचि इत्यपि सः वक्तुं शक्नुयात्, परन्तु तत्रापि या इति न उक्तवान्, यण् इत्येव उक्तवान्। लण् इत्यत्रापि नकारमपि पठितवान्। इदानीं कः प्रश्नः कृतः? लण् इत्यत्र लकारोत्तर अकारः यदि इत्संज्ञकः तर्हि रा इति प्रत्याहारवत् या इत्यादि प्रत्याहाराः अपि कर्तुं शक्यन्ते किल इति कश्चन पृच्छति। तं प्रति भट्टोजीदीक्षितपक्षीयाः किं वदेयुः? न तथा न कर्तुं शक्यते इति पाणिनिः इत्युक्ते महेश्वरः लण् इत्यत्र नकारेण सह पठति सः। यदि तव कोऽपि प्रत्याहारः इष्टः तर्हि या इत्यनेन साकं यवरट् इत्यत्र यकारेण साकं लण् इत्यत्र विद्यमान नकारं योजयित्वा लण् इत्यत्र विद्यमान अकारेण साकं तं यकारं योजयित्वा या इति प्रत्याहारं कृत्वा कार्यं निर्वोढुं शक्नुयात्। परन्तु पुनरपि लण् इति नकारं योजितवान्। तेन ज्ञायते किमिति, यद्यपि लण् इत्यत्र लकारोत्तर अकारः इत्संज्ञकः तथापि तेन साकं बहुविधप्रत्ययाः न कर्तव्याः। कुत्र अन्यानि बहूनि स्थलानि सन्ति। ङेर्यः इति विद्यते। ङेर्यः इत्यत्रापि कस्यचित् संशयः स्यात्। कः संशयः? हयवरट् इत्यत्र यकारेण साकं लण् इत्यत्र विद्यमान अकारम् इति तदुभयं योजयित्वा य इति पाणिनिः किम् उच्चरितवान् वा इति संशयः स्यात्। यस्य हलः इति सूत्रे अपि या इति विद्यते, तत्रापि सः प्रत्याहारः इति भवितुम् इति कश्चन पृच्छेतु। योचि इत्यत्रापि यः एवं स्यात्। एवं रीत्या इत्युक्ते यत्र यत्र या इति प्रयुक्तवान् तत्र सर्वत्र यथा वा रेफविषये त्वया उच्यते रप्रत्याहारविषये तथैव या इति कश्चन प्रत्याहारः पाणिनेः कदाचित् इष्टः, एवं कृतवान् इति शङ्का आगच्छेत् किल। परन्तु सा शङ्का न कर्तव्या। यदि तथा इष्टम् आचार्यस्य तर्हि लण् इत्यत्र नकारमेव सः न महेश्वरः, पाणिनिः इत्युक्ते तत्र महेश्वरः इत्यर्थः, न सः उच्चारयेत्, परन्तु उच्चारितवान्। लण् इत्यत्रापि नकारम् उच्चारितवान्। इको यणचि इति कुत्रचित् तेन नकारेण साकं प्रत्याहारमपि प्रदर्शितवान्। तेन किं ज्ञायते? लण् इत्यत्र लकारोत्तर अकारः यद्यपि अनुनासिकः, यद्यपि इत्संज्ञकः, तथापि यकारेण साकं तस्य अकारस्य तावत् प्रत्याहार घटकत्वं न भवति। अतएव सूत्रेपि नकारम् एकं प्रयुक्तवान्। एकम् उदाहरणं किमिति, इको यणचि इनो यण् इत्यादौ यण्यन् इति पठितवान्। तेन रप्रत्याहार सदृश
प्रयोगाः य इत्यादयः सन्ति किल ते रप्रत्याहारसदृशा प्रयोगाः रप्रत्याहारसदृशाः इति तावत् न मन्तव्यम् इति सः ज्ञापयति ननु नकारोच्चारणम् अकारेण सह रप्रत्याहारे एव भवति अकारेण सह रप्रत्याहारे एव भवति न यणादिः इति ज्ञापनार्थं नकारोच्चारणम् अवगतं वा अकारेण सह रप्रत्याहारः एव रप्रत्याहारे इति मास्तु अकारेण साकम् इत्युक्ते लण् इत्यस्य विद्यमान इत्संज्ञक अकारेण साकं रा इति प्रत्याहारः एव भवति अकारेण सह रप्रत्याहारः एव भवति न यणादिः अकारेण सह न यणादि प्रत्याहारः भवेत् यदि अकारेण साकं यदि यणादि प्रत्याहारः तर्हि यणादि प्रत्याहाराणां स्वरूपं य इत्येवं स्यात् तदर्थमेव अनुबन्धद्वयं समीपे पठितवान् अव्यवहित परत्र पठितवान् एकत्र एतादृश नकारमादाय प्रयोगमपि कृतवान् तेन अन्यत्र यदा तावत् या या इति श्रूयते तत्र प्रत्याहारशङ्का मास्तु तव इति यणादिः इति ज्ञापनार्थं तेन ङेर्यः यस्य हलः अवगतं तदनन्तरं योचि इत्यादौ न प्रत्याहारग्रहणं किञ्च यणोमयो द्वे वाच्ये इत्यादौ नकारेण इको यणचि इत्यादौ अकारेण च प्रत्याहारः आश्रयीयः इति कल्पने गौरवं प्रसज्येत बहुत्र यणोमयो द्वे वाच्ये इदानीं कः प्रश्नः कृतः त्वया इको यणचि इत्यत्र इको य अचि इत्येव किल सः उच्चरेत् तथा न उक्तवान् इति उक्तं किल तच्च आचार्येणैव ज्ञापितं किं कारणमिति न ज्ञातुं पारयामः आचार्यः यण् इत्येव प्रत्याहारस्वरूपं य इति यद्यपि अत्र विद्यमानः अकारः इत्संज्ञा अनुनासिकः इत्संज्ञकः तथापि य इति प्रत्याहारघटकः नैव भवति अयं किञ्च यणोमयो द्वे वाच्ये इदानीं तव त्वया प्रश्नः कुत्र कृतः इको यणचि इति तत्र याव राल इति चत्वारः वर्णाः बोधनीयाः परन्तु युको यणचि इत्यत्र तावत् सः यण् इति वदेत् ननु यणोमयो द्वे वाच्ये इत्यत्र यण् इति वदेत् इको यणचि इत्यत्र या इति यदि वदेत् तर्हि वैषम्ये बीजाभावात् तथा किमर्थं वैषम्यं बोध्याः वर्णाः के चत्वारः तर्हि किमर्थम् एवं भेदः किंच यणोमयो द्वे वाच्ये इत्यादौ नकारेण इको यणचि इत्यादौ अकारेण च प्रत्याहारः आश्रयः इति कल्पने गौरवं प्रसज्येत योचि इत्यादौ यवर्णमात्रस्यैव ग्रहणं न प्रत्याहारस्य इत्यादौ व्याख्यानाश्रये महदेव गौरवम् योचि इत्यादौ यवर्णमात्रस्यैव ग्रहणं न प्रत्याहारस्य इत्यादौ व्याख्यानाश्रयणे अथवा व्याख्यानं भवतु इत्युक्ते महद्गौरवम् अतः रप्रत्याहाराश्रयणे न किञ्चित् बाधकम् रप्रत्याहार आश्रयणे न किञ्चित् बाधकम् इति कस्य मतं कैयटस्य मतम् इदानीं रप्रत्याहार आश्रयणेन यप्रत्याहारः अपि सिद्ध्येत् इति प्रश्नः कृतः यप्रत्याहारविषये तावत् कथा अन्यथा विद्यते आचार्यः एव न इच्छति आचार्यः महेश्वरः न इच्छति अत एव नकारं पठितवान् एकत्र यण् इत्यपि उच्चारितवान् कुत्र एकत्र इत्युक्ते यणोमयो द्वे वाच्ये इति स्वीकुरु तत्र यथा वा स्वीकृतं तद्वद्विधि इको यणचि इत्यत्रापि यतः विमतं किम् इको यणचि इत्येव विमतं यत्र संशयः तदेव उदाहरणत्वेन प्रदर्शनीयं न प्रदर्शनीयं तद्भिन्नम् अन्यत् किञ्चित् प्रदर्शनीयं तदनन्तरं तद्वत् एतत् इति वक्तव्यं समझाम् इति पक्षः तस्मिन् पक्षे वदति यदि त्वदुक्तरीत्या रप्रत्याहारः इष्टः इत्युक्ते अकारः तावत् अनुनासिकः इत्संज्ञकः इष्टः तर्हि तृतीयहेतोः तावत् अव्यापकत्वम् इत्युक्ते अव्याप्तिः इति कक्षायाम् उक्तम् इति उक्तं त्वया सत्यम् अव्याप्तिः इति तावत्
लक्षणविषये भवतु व्यापकत्वं नाम सम्बन्धः नास्ति इत्युक्ते किं लोपश्च बलवत्तरः इति उक्तं किल लोपः अवश्यं भवति इत्युक्तं किल प्रकृते तावत् लोपः नास्ति इति वक्तव्यं कुत्र लकारोत्तर अकारस्य लोपः न भवति किमर्थं लोपः न भवति इत्युक्ते सा प्रक्रिया प्रदर्श्यते प्रथमं तावत् किम् इकोयण तत् उपदेशे जनुनासि अचुप्रत्याहारः न सिद्धः अन्योन्याश्रय दोष परिहारार्थं या प्रक्रिया उक्ता सा प्रक्रिया आद्रियते तृतीय हेतुः अव्यापकत्वापत्तिः इति तावत् तत्सर्वं प्रथमं वक्तव्यं तदानीमेव एतद् घटते तव तदेव वा तव लोपस्य बलवत्वेपि तत्र वा तव ओडाद तव वा तव लोपस्य बलवत्वेपि लोपश्च बलवत्तरः इत्युक्तम् एवञ्च लोपः बलवान् तथापि लोपः तत्र न प्रसक्तः कुत्र रा लन् इत्यत्र तावत् कः भेदः इत्युक्ते लन् इत्यत्र अकारस्य इत्संज्ञार्थम् उपदेशे ऋणासीत् सूत्रम् अपेक्षते नकारस्य इत्संज्ञार्थं तावत् हलन्त्यमिति सूत्रम् प्रवृत्ति अन्योन्याश्रयदोषपरिहारार्थं यः प्रक्रियाक्रमः आदृतः तद्रीत्या यदि पश्यामः प्रथमं हल्वर्णानामेव हल्वर्णानां तत्र हल् इति प्रत्याहारस्य प्रथमं तावत् हल् इति सूत्रस्य ग्रहणं तदनन्तरं तावत् हल् सूत्रे विद्यमानस्य लकारस्य इत्संज्ञा तदनन्तरं आदिरन्तेन सहिताचसूत्रेण हल् इति प्रत्याहारसिद्धिः हल् इति प्रत्याहारसिद्ध्यनन्तरं हलन्त्यमिति सूत्रस्य प्रवृत्तिः तेन अन्ते विद्यमानानां न क इत्यादीनाम् इत्संज्ञा तदनन्तरं पुनः आदिरन्तेन सहिताचसूत्रं तेन सूत्रेण तावत् अण् प्रत्याहारस्य अक् प्रत्याहारस्य अच् प्रत्याहारस्य हल् प्रत्याहारस्य सर्वेषां सिद्धिः इदानीं कः प्रश्नः प्रत्याहारे अनुबन्धानां कथम् अद्ग्रहणेषु न इति प्रश्नः भवति इदानीं सः प्रश्नः कुत्र भवति सामान्यतया यदि पश्यामः अज् विषयेपि सः प्रश्नः भवति अच् प्रत्याहारे मध्यगानाम् इत्युक्ते नकारस्य ककारस्य ङकारस्य च ग्रहणं कुतः न इति प्रश्नः लोपश्च बलवत्तरः इत्युक्ते इदानीं लोपः प्रसक्तः वा आम् किं कारणं तेषां पूर्वमे इत्संज्ञा प्राप्ता इत्संज्ञा तावत् हलन्त्यं सूत्रेण जाता परन्तु लोपः न कृतः सर्वं कार्यं समाप्तं भवतु लोपस्य अन्ते प्रवृत्तिः भवतु इति तावत् अच् इति प्रत्याहारः क्रियते तदनन्तरं नकारस्य तावत् नकारस्यापि ग्रहणं प्रसक्तं तदानीं लोपश्च बलवत्तरः इत्यनेन तस्य ग्रहणाभावः सत्यं वा तत्र आगच्छ हल् इति विद्यते किल तस्मिन्नपि प्रत्याहारे अयं प्रश्नः भवेत् किमर्थं ग्रहणं न इति इत्युक्ते आचारात् इति एकः हेतुः भवतु किमर्थम् आचारः इत्युक्ते अप्रधानत्वात् इति एवञ्च अप्रधानाः अन्ये अप्रधानाः सन्ति हकारादिषु अकारः उच्चारणं ते सर्वेपि निवर्तन्ते परन्तु इदानीम् अन्यः कः हयवरट् इत्यत्र टकारः लण् इत्यत्र नकारः इति एते सर्वे अवशिष्टाः एतैः साकं लण् इत्यत्र अकारोपि अवशिष्टः कः इदानीं तस्य लोपे कः हेतुः उक्तः लोपश्च बलवत्तरः लोपः कस्य भवति इत्संज्ञकस्य इदानीं इत्संज्ञा कस्य जाता हल्वर्णानामेव इत्संज्ञा जाता तर्हि तेषाम् इत्संज्ञा विद्यते इति कारणात् तेषां लोपः भवति सः लोपः बलवत्तरः एवञ्च गतः कः इदानीम् अवशिष्यते अकारः यदि अकारः अवशिष्यते तर्हि किं भवति हल् इति शब्दवाच्यत्वम् अकारस्यापि स्यात् हल् प्रत्याहारवाच्यत्वं हकारस्यापि स्यात् किञ्च अयं प्रश्नः न इदानीं तावत् तृतीयस्तरे अथवा चतुर्थस्तरे एव अस्माभिः प्रश्नः क्रियते वस्तुतः अयं प्रश्नः कुत्र उदयात् द्वितीयस्तरे एव उदयात् कथं पश्यतु हलन्त्यं हलि अन्त्यम् इत्युक्ते हल् सूत्रे अन्त्यम् इत्संज्ञा स्यात् कः केवलं लकारस्य इत्संज्ञा तदनन्तरम् आदिरन्तेन संहिता तेन किं क्रियते प्रत्याहारः कः प्रत्याहारः क्रियते हल् प्रत्याहारः क्रियते
हल् प्रत्याहारः क्रियते किल इदानीं तावत् हल् इत्यनेन सर्वेषां ग्रहणं स्यात् केषां मध्यगानां स्वस्य च मध्यगाः के सन्ति हकारादिषु अकाराः सन्ति तेषाम् तेषां तावत् उच्चारणार्थकत्वात् उच्चारणार्थकत्वम् इत्युक्ते अयम् अभिप्रायः अयं वर्णः उच्चारणार्थम् आगतः उच्चारणकार्ये समाप्ते सः स्वतः निवर्तते इत्यर्थः किमर्थम् आगतः पाकार्थम् आगतः पाके समाप्ते सः स्वयं गच्छेत् पाकार्थम् आगतः इदानीं तावत् पूजार्थं गच्छति इत्युक्ते पूजार्थम् आगतः इति वक्तव्यम् अवगतं वा वैदिकः वा पाचकः वा पाचकः इत्युक्ते पाकं समाप्य सः गच्छेत् तद्वत् हकारादिषु विद्यमान अकाराः निवर्तन्ते अत्रापि कः प्रश्नः स्यात् हयवर्ट् इत्यत्र टकारः तस्य टकारस्य ग्रहणम् अस्ति वा न वा इति प्रश्नः इदानीं भवेत् लण् इत्यत्र नकारस्य विषये ञमगणनं मका सर्वेषामपि अन्त्यानां विषये एतेषां ग्रहणं वा न वा इति प्रश्नः भवेत् प्रश्नस्य उत्तरं प्रयच्छतु कः किम् उत्तरम् आचारः भवतु अप्रधानः अन्ते विद्यमानः अप्रधानः लोपश्च बलवतरः इत्युक्तं किल एतेषां लोपः न भवति किं कारणम् अस्मिन् स्तरे एतेषाम् इत्संज्ञा एव न जाता द्वितीयस्तरे इतः परम् अस्माभिः किं कर्तव्यं पुनरपि हलन्त्यम् इति सूत्रम् आवृतस्य सूत्रस्य उपदेशे अन्त्यं हल् इत् स्यात् इति अर्थः वर्णनीयः तदानीमेव हयवर्ट् इत्यत्र टकारस्य इत्संज्ञा स्यात् एवञ्च इदानीं किं न भवति इत्संज्ञा नास्ति तर्हि लोपश्च बलवत्तरः इति अयं हेतुः हल् प्रत्याहारविषये द्वितीयस्तरे एव किम् अव्यापकः स्यात् अयं हेतुः अथवा एवं भवतु अयं हेतुः अव्याप्तः इत्यपि वक्तुं शक्नुमः व्याप्तः इति शब्दे सम्बद्धः इत्यर्थः एवञ्च तत्र अव्याप्तिः इति अयं शब्दः लक्षणविषये एव प्रयोक्तव्यः इत्युक्ते योगरूढः भवतु इदानीं यदि सामान्यतया यौगिकशब्दः अयं हेतुः अत्र अव्याप्तः इत्युक्ते असम्बद्धः तदेव किल अव्यापकत्वमिति तथापि तद् अतीव क्लेशः नास्ति तर्हि किं भवति लोपश्च बलवत्तरः इति अयं हेतुः हल् विषयेपि भवति हल् इत्यत्र विद्यमान अकारोपि इदानीं किं जातं द्वितीयस्तरे त्वद्रीत्या लकारोत्र अकारः इत्संज्ञकः किल तस्य हयवर्ट् इत्यादिषु विद्यमानस्य टकारस्य नकारस्य एतस्य च मध्ये भेदः एव नास्ति तेषामपि इत्संज्ञा नास्ति अकारस्यापि इत्संज्ञा नास्ति तर्हि लोपश्च बलवत्तरः इति अयं हेतुः द्वितीयस्तरे सर्वत्र अव्याप्तः तर्हि तस्मिन् तत्स्थलानुरोधेन किं वक्तव्यं हल् इति प्रत्याहारवाच्यत्वं हयवर्ट् इत्यत्र विद्यमान टकारस्य स्यात् भवतु नाम को वा दोषः यद्यपि अत्र त्यज्यते तथापि किं कपै तन्न खाफ छाठ थ चटतौ इत्यत्र चाट इत्यत्र तस्य ग्रहणं भवति हयवर्ट् इत्यत्र ट इति विद्यते स एव टा इति तत्र श्रूयते लण् इत्यत्र न इति विद्यते ञमगणनम् इत्यत्र नकारः श्रूयते ञमगणनं लण् ञमगणनं ञमगणनं झभञ् ञ इति विद्यते ञमगणनम् इति विद्यते घडधष् षा इति विद्यते शशसर् तर्हि यद्यपि अन्ते श्रूयमाणानाम् एतेषां ग्रहणेन विधिसूत्रेषु महान् दोषः जातः इति नास्ति परन्तु हल् लण् इत्यत्र विद्यमानस्य अकारस्य ग्रहणे सति महान् दोषः द्वितीयस्तरे प्रथमं तावत् लोपश्च बलवत्तरः इति तत् नान्वेति सर्वत्र नान्वेति तत्र इतर टकारादिषु अन्वय अभावे दोषः नास्ति किं
हल् इत्युक्ते द्विवारं टकारस्य ग्रहणं न इत्युक्ते द्विवारं नकारस्य ग्रहणं भवतु प्रयोगे कश्चन नकारः यदि विद्यते सः अनुबन्धरूपः नकारः अननुबन्धरूपः नकारः इत्यत्र नास्ति क्लेशः न परन्तु अकारः यदि गृह्येत त्वद्रीत्या तर्हि द्वितीयस्तरे हलन्त्यमिति सूत्रस्य आवृत्तस्य सूत्रस्य उपदेशे अन्त्यं हल् इत् स्यात् इत्युक्ते यस्मिन् वा उपदेशे यदि अकारः अन्त्यः स्यात् कुत्र इदानीं त्यदादीनाम् अह इति विद्यते आ इति विद्यते सः उपदेशः अन्त्यः स एव आदिः लोपः स्यात् किं कारणं सः इदानीं हल् पदवाच्यत्वं तत्र विद्यते उपदेशः विद्यते अथवा ङेर्यः तत् स्वीकुरु इदानीं ङेर्यः यः किं यः इति अयं कः आदेशः आदेशरूपो उपदेशः अत्र अन्त्यः कः यकारोत्तराकारः सः अस्मिन् स्तरे तावत् इदानीं सः हल् तस्य लोपः स्यात् इत्संज्ञां प्राप्य लोपः विद्यते किल तादृशभाग्यम् इतरेषाम् अज्वर्णानाम् अनुनासिकत्वात् इत्संज्ञा विद्यते किल तादृशभाग्यम् इतरेषाम् अनुनासिकत्व अभावेपि इत्संज्ञा भवति तदेव सः तावत् पदत्वसिद्धये सः ङेर्यः इति या प्रयोगे कः विद्यते याय रामायः न रामाय या इत्येव किल एवं च स एव उपदेशः इदानीं कः क्लेशः इत्युक्ते इतरेषाम् अकाराणाम् उच्चारणार्थकत्वं लन् इत्यत्र विद्यमानस्य अकारस्य उच्चारणार्थकत्वं नास्ति त्वद्रीत्या कालान्तरे तस्य यद्यपि इदानीं सः अनुनासिकः भवतु अनुनासिकत्वे सिद्धेपि इत्संज्ञा न प्राप्ता कदा द्वितीयस्तरे तदानीं तस्य अनुनासिकस्य अकारस्य इत्संज्ञा अनुनासिक हल् संज्ञा बोध्यत्वम् अनुनासिक अकारस्य यत् कुत्रापि यदि अयमपि ङेर्यः इति तदपि त्यज्यताम् अन्यत्र कुत्रापि यदि अन्ते इति अनुनासिकः स्यात् तर्हि तस्य किं भवति इत्संज्ञा भवति प्रथमं लोपः न इत्संज्ञा भवति लोपः भवति एवं च अनुनासिक अकारस्य हल्त्वं तावत् दुर्वारं हल्त्वं दुर्वारं तेन कः दोषः इति तदपि त्यज्यताम् इदानीं लोपश्च बलवत्तरः इति कः उक्तवान् भाष्यकारः तर्हि तस्य वचनम् असाधु स्यात् लोपः तत्र भवति किल लोपश्च किं कारणम् इत्युक्ते लोपः एव न प्राप्तः लोपे प्राप्ते एव सः बलवत्तरः इति वक्तुं शक्नुमः लोपः अप्राप्तः एवञ्च लोपश्च अप्राप्तः लोपः प्राप्तः इव व्यवह्रियते तस्य बलवत्तरत्वमपि सूच्यते तदुभयम् असाधु स्यात् इति वदति अनन्तरं पश्यामः वा